पाठ त्रयोदशः सन्मित्रम् पुरा कश्चन सुदामा नाम अतिदरिद्रः परम धार्मिकः विप्रः आसीत्। सः श्रीकृष्णस्य परमः सखा भक्तश्च आसीत्। सः परिवारेण सह अत्यंत दारिद्र्यात् जीवनम् अयापयत्। एकदा धनहीना संत्रस्ता तस्य भार्या अवदत्, विप्र, साक्षात् त्रियपतिः श्रीकृष्णः तव सखा, तत् कथं भवान् तं किञ्चतः धनं न याचते? सः अवश्यमेव अस्माकं दारिद्र्यपीडितं कुटुम्बं दृष्ट्वा प्रचुरं धनं दास्यति, अत्र न संशयः। सुदामा पत्न्याः अनुरोधेन द्वारिकां प्रति अचलत्। मित्राय दातुं गृहे किञ्चित् नासीत्, अतः तस्य भार्या प्रातिवेशिकस्य गृहात् तण्डुलान् आनीय ब्राह्मणाय अयच्छत्। अनिच्छन् अपि विप्रः केवलं श्रीकृष्णदर्शनाय द्वारकापुरीम् अगच्छत्। श्रीकृष्णस्य प्रासादस्य सम्मुखं स्थित्वा सः अचिन्तयत्, महाराजस्य श्रीकृष्णस्य दर्शनं कथं भवेत्। सः द्वारपालं निजनाम अवदत्, परन्तु द्वारपालैः सः निषिद्धः। ततः सन्देशवाहकस्य मुखात् सुदामा इति नाम श्रुत्वा श्रीकृष्णः धावन् प्रासादद्वारम् आगतः। सः मित्रस्य जीर्णानि वस्त्राणि च शुष्कं मुखं दृष्ट्वा स्तब्धः जातः, तस्य नेत्रे च अश्रूणि अपतन्। सः पुलकितः भूत्वा मित्रस्य दृढम् आलिङ्गनम् अकरोत्। प्रेमपूर्वकं सुदामानं सिंहासने व्यवस्थाप्य रुदन् श्रीकृष्णः जलेन तस्य पादप्रक्षालनम् अकरोत्। स्नानं भोजनं च कृत्वा तौ बाल्यावस्थायाः वार्ताम् अकुरुताम्। तदैव श्रीकृष्णः सुदामानम् अपृच्छत्, भ्रातृजायया, मह्यं किम् उपहारः प्रेषतिः? मह्यं यच्छ। एतत् उक्त्वा श्रीकृष्णः स्वयमेव तान् तण्डुलान् गृहीत्वा खादति स्म। मोदमानः सुदामा कानिचिद् दिनानि प्रासादे उषित्वा श्रीकृष्णस्य दर्शनैः आत्मानं धन्यं मन्यमानः राजसुखम् अन्वभवत्। तदनन्तरं सः स्वगृहं गन्तुं श्रीकृष्णम् आज्ञाम् अयाचत्। नियस्पृह सुदामा कृष्णं धनं न याचितवान्, श्रीकृष्णः अपि तस्मै किमपि न प्रायच्छत्। परं गृहम् आगत्य स्वपत्नीम् अलङ्कारैः शोभनैः वस्त्रैः च सुसज्जितां दृष्ट्वा, कुटीरस्थाने प्रासादं दृष्ट्वा सुदामा अवाजानात् यत् स्वमित्रस्य कृपया एव सः सर्वसुखम् अलभत्। अतः विपत्तौ यः मित्रस्य दुःखानि नाशयितुं प्रयतते सः एव सन्मित्रं भवति। विशेष शत्र प्रत्यय परस्मै पद धातु में लगता है, जबकि शानच प्रत्यय आत्मने पद धातु में लगता है। दोनों ही प्रत्यय विशेषण के रूप में प्रयुक्त होते हैं, जैसे रुदन बालकः, पुरस्कारम लभमानः बालकः।